இந்த தினத்தில் நாம் மிக அரிதான அதிசக்தி வாய்ந்த ஆதிசங்கரர் இயற்றிய ஸ்ரீ சிவகேசாதி பாதாந்த வர்ணன ஸ்தோத்திரம் பாராயணம் செய்யலாம். இது கேசத்திலிருந்து பாதம் வரை ஒவ்வொரு அங்கமாக வர்ணிப்பதையே கேசாதி பாதாந்த வர்ணன ஸ்தோத்திரம் அப்படின்னு சொல்லப்படுது. இதை சொல்வதால் ஒருவரது தீவினைகள் அழியும், அனைத்து செல்வங்களும் வந்து சேரும், சர்வ மங்களங்களையும் தரக்கூடியது இந்த சிவஸ்தோத்திரம். இந்த தினத்தில் நாம் அதை பாராயணம் செய்து பலன் பெறுவோம். ஸ்ரீ சிவ கேசாதி பாதாந்த வர்ணன ஸ்தோத்திரம். देया सुमूर्ध्नि राजत्सरससुरसरित्पारपर्यन्तनिर्यत् प्रांशुस्तम्भाः पिशङ्गाः तुलितपरिणता रक्तशालीलतावः दुर्वारापत्तिगर्तश्रित निखिलजनोत्तारणे रज्जुभूताः घोरा घोर्वीरुहाली दहनशिखिशिखाः शर्मशार्वाः कपर्दाः कुर्वन्निर्वाणमार्गप्रगमपरिलसत् रूप्यसोपानशङ्कां शक्रारीणां पुराणां त्रयविजयकृतस्पष्टरेखायमाणम् अव्यादव्याजमुच्चैः अलिकहिमधरादित्यकान्तस्त्रिदोत्य जाह्नव्याभं मृडानि कमितुरुडुपरु पाण्डरं वस्त्रिपुण्ड्रम् क्रुध्यद्गौरी प्रसादानति समयपदाङ्गुष्ठसङ्क्रान्तलाक्षा बिन्दुस्पर्धि स्मरारेः स्फटिकमणिदृशन्मग्नमाणिक्यशोभम् मोद्युद्यद्दिव्यसिन्धोः पतितशपरिका कारिवो मास्तकं स्तात् दस्तोकापत्तिकृत्यै हुतवः कणिका मोक्षरूक्षं सदाक्षी भूत्यै दृग्भूतयो स्याद्ददहि महिमरुग्बिम्बयो स्निग्धवर्णः दैत्यौगध्वंसशंसि स्फुट इव परिवेशावशेषो विभाति सर्गस्थित्यन्तवृत्तिर्मयि समुपगतेतीव निर्वृत्तगर्भं शर्वाणि भर्तुरुच्चैः युगलमथ ददद्विभ्रमं तद्भ्रुवोर्वः युग्मे रुग्मां जपिङ्गे ग्रह इव पिहिते द्राग्ययोः प्राग्दुहित्रा शैलस्य ध्वान्तनीलाम्बर रचित बृहत् कञ्चुको ब्रूत्प्रपञ्चः ते त्रैनेत्रे पवित्रे त्रिदशवरघटामित्रजैत्रोग्रशस्त्रे नेत्रे नेत्रे भवेतां द्रुतमिह भवतामिन्द्रियाश्वान्नियन्तुम् चण्डी वक्त्रार्पणे चोः तदनु भगवतः पाण्डुरुक् पाण्डुगण्ड प्रोद्यत्कण्डूं विनेतुं वितनुत इव ये रत्नकोणैर्विगृष्टिम् चण्डार्चिर्मण्डलाभे सततनतजनध्वान्तकण्डातिशौण्डे चाण्डीशेते श्रियेस्ताम् अधिकमवनता कण्डले कुण्डले वः कट्वाङ्गोदग्रपाणेः स्फुटविकटपुटो वक्त्ररन्ध्रप्रवेश प्रेप्सूदञ्चत्पणोरुष्वसदति धवला हीन्द्रशङ्कां ददानः युष्माकं कम्रवक्त्राम्बुरो हपरिलसत्कर्णिकाकारशोभः शश्वत्राणाय भूयादळमति विमलो तुङ्गकोणः सगोणः क्रुध्यत्यद्दाययोः स्वां तनुमतिलसतोर्बिम्बितां लक्षयन्ति भर्त्रे स्पर्धातिनिघ्ना मुहुरितरवधू शङ्कया शैलकन्या युष्मांस्तौ शश्वदुच्चैः अबहुलदशमी शर्वरी शातिशुभ्रौ अव्यास्तां दिव्यसिन्धोः कमितुरवणमल्लोकपालौ कपोलौ। यो भासाभात्युपान्तस्थित इव निभृतं कौस्तुभो द्रष्टुमिच्छन् सोतस्नेहान्नितान्तं गलगतगरलं पत्युरुच्चैः पशूनां प्रोद्यत्प्रेम्णा यमार्द्रा पिबति गिरिसुता सम्पदः सातिरेका लोकाशोणीकृतान्ता यदधरमहसा सोदरो वो विदत्ताम् अत्यर्थं राजतेय वदनशशधरादुद्गलच्चारुवाणी पीयूषाम्बः प्रवाह प्रसरपरिलसत्पेण बिन्द्वावलीव देयात् सा दन्तपङ्क्तिः चिरमिह दनुदायाददौवारिकस्य द्युत्या दीप्तेन्दुकुन्दच्छविरमलतर प्रोन्नताग्रामुदम्बः न्यक्कुर्वन्नुर्वराभृण्णिभगणसमयोत् दुष्टमेघौघघोषम् स्फूर्जद्वाद्युत्थितोरुध्वनितमपि परब्रह्मभूतो गभीरः सुव्यक्तो व्यक्तमूर्तेः प्रकटितकरणः प्राणनाथस्य सत्याः प्रीत्या वः संविदत्यात् फलविकलमलं जन्मनादः सनादः भासायस्य त्रिलोकी लसति परिलसत्पेन बिन्द्वर्णवान्तर्व्यामग्ने वाति गौरस्तुलितसुरसरिद्वारि पूरप्रसारः पीनात्मा दन्तभाभिः वृषमहहकाराति भीमः सदेष्टां पुष्टां तुष्टिं कृषीष्टस्फुटमिह भवता मट्टहासोष्टमूर्तेः सद्यो जाताख्यमाप्यं यदुविमलमुदग्वर्ति यद्वामदेवं नाम्ना हेम्ना सदृक्षं जलदनिभमघोरहव्यं दक्षिणं यत् यद्बालार्कप्रभं तत्पुरुषनिगदितं पूर्वमीशानसंज्ञं यद्दिव्यं तानि शम्भोः भवदभिलषितं पञ्चदद्युर्मुखानि आत्मप्रेम्णो भवान्याः स्वयमिव रचिता सादरं साम्वनन्या मश्यातिस्रः सुनीला जननि भगररेखास् समाभान्ति यस्याम् आकल्पानल्पभासा वृषरुचिरतरा कम्बुकल्पाम्बिकायाः पत्युः सात्यन्तमन्तर्विलसतु सततं मन्तरा कन्दरावः वक्त्रेन्दोर्दन्तलक्ष्म्याः चिरमदरमहाकौस्तुभस्याप्युपान्ते सोत्तानां प्रार्थयन् यः स्थितिमचलभुवे वारयन्त्यै निवेशम् प्रायुङ्क्ते वाशिषो यः प्रतिपदममृतत्वे स्थितः कालशत्रोः कालं कुर्वन् गलम्बः हृदयमयमलं क्षालयेत् कालकूटः प्रौढप्रेमाकुलायाः दृढतरपरिरम्भेषु पर्वेन्दुमुख्याः पार्वत्याश्चारुचामि करवलयपदैरङ्कितं कान्तिशाली रङ्गन्नागाङ्गदाढ्यं सततमविहितं कर्म निर्मूलयेतत् दोर्मूलं निर्मलं यत् धृतिदुरितमपास्यार्जितं दुर्जटेर्वः कण्ठाश्लेषार्थमाप्ता दिव इव कमितु स्वर्गसिन्धो प्रवाहाः क्रान्त्यै संसारसिन्धोः स्फटिकमणिमहा सङ्क्रमाकारदीर्घाः तिर्यग्विष्कम्बभूताः त्रिभुवनवसतेर्भिन्नदैत्ये बदेहाः बाहावस्थाहरस्य द्रुतमिह निवहान्नखसां संहरन्तु वक्षो दक्षद्विशोलम्। स्मरभरविनमद्दक्षजाक्षीणवक्षो जान्तर्निक्षिप्तशुम्भन्मलयजमिलितोद्भासि भस्मोक्षितं यत् क्षिप्रं तद्रूपचक्षुश्रुतिगणपन रत्नौगभाभीक्ष्णशोभं युष्माकं शश्वदेनः स्फटिकमणिशिलामण्डलाभं क्षिणोतु। मुक्ता मुक्ते विचित्रा कुलवलिलहरी जालशालिन्यवाञ्छन् नाभ्यावर्ते विलोलद्भुजगवरयुते कालशत्रोर्विशाले युष्मच्चित्तत्रिधामा प्रतिनवरुचिरे मन्दिरे कान्तिलक्ष्म्याः शेतां शीतांशु गौरे चिरतरमुदरक्षीरसिन्धौ सलीलं वैयाग्रीयत्र कृत्तिः स्फुरति हिमगिरेर्विस्तृतोपत्यकान्तः सान्द्रावश्याय मिश्रा परित इव वृता नीलजीमूतमाला आबद्धाहीन्द्रकाञ्ची गुणमतिपृथुलं शैलजा क्रीडभूमिः तद्वो निःश्रेयसे स्याज्जगणमतिगणं बालशीतांशुमौलेः पुष्टावष्टम्बभूतौ पृथुतरजगणस्यापि नित्यं त्रिलोक्याः सम्यग्वृत्तौ सुरेन्द्र विरदवरकरोदारकान्तिं ददानौ सारावूरुपुरारेः प्रसभमरिघटागस्मरौ भस्मशुभ्रौ भक्तैरत्यार्द्रचित्तैरधिकमवनतौ वाञ्छितं वो विदत्ताम् आनन्दायेन्दुकान्तो फलरचितसमुद्गायिते ये मुनीनां चित्तादर्शं निदातुं विदधति चरणे ताण्डवा कुञ्चनानि काञ्ची भोगीन्द्रमूर्णां प्रतिमुहुरुपदानायमाने क्षणं ते कान्तेस्तामन्तकारेः द्युतिविजितसुधा भानुनी जानुनीवः मञ्जीरीभूतभोगि प्रवरगणपना मण्डलान्तर्नितान्तव्यादीर्घानर्घरत्न द्युतिकिसलयिते स्तूयमाने द्युसद्भिः बिभ्रत्यौ विभ्रमं वः स्फटिकमणिबृहद्दण्डवद्भासिते ये जङ्गे शङ्केन्दुशुभ्रे वृषमिह भवतां मानसे शूलपाणेः अस्तोकस्तोमशस्त्रैः अपचितिममलां भूरिभावोपहारैः कुर्वद्भिः सर्वदोच्चैः सततमभिवृतौ ब्रह्मविद्देवलाद्यैः सम्यक् सम्पूज्यमाना विह हृदि सरसि वाणिशं युष्मदीये शर्वस्य क्रीडतां तौ प्रपदवरबृहत्कच्छपावच्च भासौ यस्वस्यैकांशपातादतिबहलगलद्रक्तवक्त्रं प्रणुन्न प्राणं प्राक्रोशयन् प्राङ् निजमचलवरं चालयन्तं दशास्यं पादाङ्गुल्यो दिशन्तु द्रुतमयुगदृशः कल्मषप्लोषकल्याः कल्याणं पुल्लमाल्यप्रकरविलसिता वः प्रणद्दाहिवल्यः प्रह्व प्राचीनबर्हिः प्रमुखसुरवरप्रस्फुरन् मौलिसक्त ज्यायो रत्नोत्करोस्रैः अविरतममला भूरिणि राजिताया प्रोदग्राग्रा प्रदेया ततिरिव रुचिरा। तारकाणां नितान्तं नीलग्रीवस्य पादाम्बुरुखविलसिता सा न काली सुखं वः। सत्या सत्याननेन्दावपि सविदगते ये विकासं ददाते स्वान्ते स्वान्ते लभन्ते श्रियमिह सरसे वामराये ददानाः। लोलं लोलम्बकाणां कुलमिव सुधियां सेवते ये सदास्तां भूत्यै भूत्यै न पाणेः विमलतररुचस्ते पदाम्बोरुहे वः। येषां रागादिदोषाक्षतमतियतयो यान्ति मुक्तिं प्रसादात् ये वा नम्रात्ममूर्तिर्द्युसदृशि परिषण्मूर्निशेषायमाणाः। श्रीकण्ठस्यारुणोद्यच्चरणसरसिज प्रातितास्ते भवाख्याः पारावाराचिरं वः दुरितहतिकृतस्तारयेयुः परागाः। भूम्ना यस्यास्तसीम्ना भुवनमनुसृतं यत्परं धाम धाम्ना साम्ना माम्नाय तत्त्वं यदपि च परमं यद्गुणातीतमाद्यं यच्चांहोहन्निरीहं गहनमिति मुहुः प्राहुरुच्चैर्महान्तः। माहेशं तन्महो मे महितमहरहर्मोहरोहं निहन्तु। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीशिवकेशादिपादान्त वर्णनस्तोत्रं सम्पूर्णं. श्रीगुरुभ्यो नमः. மிக அரிதான சக்தி வாய்ந்த ஸ்தோத்திரம் இதை இந்த தினத்தில் நாம் பாராயணம் செய்து பலன் பெறுவோம். நல்லதே நடக்கும். நமஸ்காரம்.